देहि सौभाग्यमायोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुषो देहि सर्वस्वरूप सर्वेषु सर्वशक्तिसमन्विते भव्यत्रायिणो देवी दुर्गे देवी नमस्तुते। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। जय तं देवी चामुण्डे जय भूतातिहारिणी जय सर्वगते देवी कालरात्रि नमस्तुते। हरि ओम भो देव देवरूपं कर्म साध्य विघ्नकृतं यावत् पूजा समाप्ति स्यात् तावत् त्वां सुखितो भव। भक्तादीप प्रवक्ष्यामि देवाय परमात्मने त्राहि मां निर्यात गुरुरादिपुरज्योति नमस्तुते। दीपुरज्योति परब्रह्म दीपुरज्योति जनार्दन दीपो हरतु मे पापं दीपुरज्योति नमोस्तुते। शुभं करोतु कल्याणम् आरोग्यं सुखसम्पदां मम बुद्धि प्रकाशाय पूजा ज्योति नमोस्तुते। दीपदेवाय नमः धर्मराजाय नमः। हरि ओम स्वस्ति नः इन्द्रो विदप्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः कारितो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु मरुतः पितृमातरः सुभञ्जामानो विदते कुजमयः विदते वामनवः सुरगततो विषेणो देवाय वशागमानि भद्रं गणे भेदिन्याम देवा भद्रं पशेमाश विजत्राः इति धैर्यं दयितवागु सतनो विमते महिते वहितं जदायुः तदविनुतरतो वन्ति देवाय प्राणचक्रा जरसन्तनूनां पुत्रासो जप्रतिचरो भवन्ति मानो मध्यारी विजताय सन्तोः अदितिर्विदेवा अदति पञ्चजनाय दति जातमदति जनितम् ॐ देहो शान्ति अन्तरिक्षं शान्तिः पृथिवी पतयः शान्तिः विदेवा शान्तिः ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिः यतो यतः समीहते ततो न अभयं कुरु तनः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विद्वानि देव जगदुरितानि परातु जगवरातन्नयातु। ॐ शान्तिः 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 सर्वारिष्ट शान्तिः शान्तिः